शरीरं सुरूपं तथा वा कळत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्तिं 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 कळत्रं धनं पुत्रपौत्रादिसर्वं गृहं बान्धवा सर्वमेतादिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्तिं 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 तदक्तिम् षडङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्तिं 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 तदक्तिम् विदेशेषु मान्या स्वदेशेषु धन्या सदाचारवृत्तेषु मत्तो न चान्या मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्तिं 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 क्षमामण्डले भूपालवृन्दै सदा सेवितं यस्य पादारविन्दं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्तिं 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 तदक्तिम् यशो मे गतं भिक्षुदान प्रताप जगद्वस्तु सर्वं करेय प्रसादत् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्किं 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 न भोगे न योगे न वामाजिराजौ न कान्तामुखेनैव वित्तेषु चित्तं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्किं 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 तदक्किम् अरण्येन वासस्य गेहेन कार्ये न देहे मनोवर्तते मत्वनर्घ्ये मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदक्किं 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 तदक्किम् गुरोरष्टकं यः पठेत् पुण्यदेहि यतिर्भूपतिर्ब्रह्मचारी च गेहि लभेद्वाञ्छितार्थं पदं ब्रह्मसज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नं गुरोरुक्तवाक्ये मनो यस्य लग्नं गुरोरुक्तवाक्ये मनो यस्य लग्नम्।